नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो उवजायानां नमो लोये सवसाहुनम् एसो पञ्चनमुकारो सौवपावपनासनो मङ्गलाणं च सवेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानां नमो सिद्धानां नमो आयर्यानां नमो
उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं एसो पञ्चनमुत्कारो सव्वपावपनाशनो मङ्गलानं च सव्वेसीं पाढमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो उवजायानं नमो लोये सव्वसाहुनं
एषो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेषां पाठमं हवै मङ्गलम् नमो अरिहन्तानां नमो सीतानां नमो आयर्यानां नमो उवजायानं नमो लोये सर्वसाहुनम् एषो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेषां पाठमं हवै मङ्गलम् नमो अरिहन्तानां नमो सीतानां नमो आयर्यानां नमो उवजायानं नमो लोये सर्वसाहुनम् एषो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेषां पाठमं हवै मङ्गलम् नमो अरिहन्तानां नमो सीतानां नमो आयर्यानां नमो उवजायानं नमो लोये सर्वसाहुनम् एषो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेषां पाठमं हवै मङ्गलम् नमो अरिहन्तानां नमो सीतानां नमो आयर्यानां नमो उवजायानं नमो लोये सर्वसाहुनम् एषो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलाणं च सर्वेषां पाठमं हवै मङ्गलम्